नमस्कारः मित्राणि। अहम् अस्मि तनुश्री पालः। अहं काल्ना महाविद्यालयस्य शिक्षकशिक्षणविभागस्य एका प्रशिक्षणार्थी। अद्यतनपाठः अस्माकं ग्रामः। श्रेणी अष्टमी। अस्माकं ग्रामस्य नाम देवीपुरः। पश्चिमबङ्गस्य मेदिनीपुर मण्डले अयं ग्रामः। अर्थात् अहं यस्मिन् ग्रामे निवसति तस्मिन् ग्रामस्य नाम देवीपुरः। पश्चिमबङ्गस्य मेदिनीपुर मण्डलान्तर्गते देवीपुर नाम ग्रामः। ग्रामं निकषा एका नदी प्रवहति। अर्थात् देवीपुर ग्रामस्य निकटे एका तटिनी स्रोतस्विनी वा प्रवहति। अस्माकं ग्रामः शोभनः शान्तः उन्नतः च। ग्रामस्य मध्यभागे चलति रेलसड़कः। अर्थात् देवीपुरे रेलसड़कः अस्ति यः ग्रामस्य मध्यभागे स्थितमस्ति। सड़कं उभयतः गृहाणि जलाशयानि च वर्तन्ते। अर्थात् ग्रामस्य सड़कं द्वयोपार्श्वे गृहाणि आलयानि वा जलाशयानि अर्थात् सरोवराणि नदी इत्यादीनि च वर्तन्ते। अस्ति अत्र एकः प्राथमिकविद्यालयः एकः उच्चमाध्यमिकविद्यालयश्च अस्ति। अर्थात् देवीपुरः नाम ग्राममध्ये एकः प्राथमिकविद्यालयः एकः उच्चमाध्यमिकविद्यालयः अस्ति। ग्राम्यबालकबालिकाः मनोयोगसहकारेण अस्मिन् विद्यालये पठन्ति। देवीपुरग्रामस्य अधिकांशजनाः शिक्षिताः। तथापि कुम्भकाराः कर्मकाराः धीवराः नापिताश्च समाजबान्धवाः अस्मिन् ग्रामे निवसन्ति। अर्थात् ग्राममध्ये यः मृत्तिकाघटान् करोति लौहसामग्रिकः यः करोति यः मत्स्यं गृह्णाति इत्यादि समाजबान्धवाः वासं कुर्वन्ति। ग्रामस्य प्रान्तभागे वर्तते एका शीतलादेव्याः मन्दिरं। भक्तारस्तत्र नित्यं गच्छन्ति पूजार्चनाय। अर्थात् देवीपुरग्रामस्य अन्ते एका शीतलादेव्याः मन्दिरम् अस्ति। तत्र आस्तिकग्रामवासिनः पूजार्चनाय निमित्तं प्रत्यहं गच्छन्ति। मन्दिरस्य पुरतः एकः विशालः सरोवरः अस्ति। ग्राम्यबालकाः तत्र जले अवगाहन्ति क्रीडन्ति च। अर्थात् शीतलादेव्याः मन्दिरस्य अग्रभागे एकः बृहत् जलाशयः अस्ति यत्र ग्राम्यबालकाः स्नानं कुर्वन्ति क्रीडन्ति च। अस्माकं ग्रामे परितः शस्यः श्यामलानि क्षेत्राणि सन्ति। ग्रामवासिनः परिश्रमेण शस्यम् उत्पादयन्ति। अर्थात् देवीपुर नामक ग्रामे विपुलः धान्यक्षेत्राणि गोधूमक्षेत्राणि सन्ति। जीविकाया निमित्तं ग्राम्यकृषकाः कष्टेन परिश्रमेण वा शस्यम् उत्पादयन्ति। ते सर्वे यापयन्ति सरलं जीवनम्। अर्थात् देवीपुरस्य अधिकांश ग्रामवासिनः अतीव सारल्येन सह जीवनम् अतिबाहित करोति। अस्माकं ग्रामः एकः आदर्शः ग्रामः। अयं शान्तः ग्राम्यपरिवेशः मम अतीव प्रियः। धन्यवादः।